अथ श्रीमूकपञ्चशती स्तुतिशतकं श्लोकास् 31-35। मरकतरुचां प्रत्यादेशं महेश्वरचक्षुषाम् अमृतलहरीपूरं पारं भवाख्यपयोनिधेः सुचरितफलं काञ्चीभाजो जनस्य पचेलिमं हिमशिखरिणो वंशस्यैकं वतं समुपास्महे प्रणमनदिनारम्भे कम्पानदी सखितावके सरसकवितोन्मेषः पूषा सतां समुदञ्चितः प्रतिभटमहाप्रौढप्रोद्यत्कवित्वकुमुद्वतीं नयति तरसा निद्रामुद्रां नगेश्वरकन्यके शमितजडिमारम्भा कम्पातटी निकटे चरी निहतदुरितस्तोमा सोमार्धमुद्रितकुन्तला फलितसुमनोवाञ्छा पाञ्चायुधी परदेवता सफलयतु मे नेत्रे गोत्रेश्वरप्रियनन्दिनी मम तु धिषणा पीड्या जाड्यातिरेककथं त्वया कुमुदसुषमा मैत्री पात्रीवतंसितकुन्तलाम् जगति शमितस्तम्भां कम्पानदीनिलयामसौ श्रयति हि गलत्तन्द्रा चन्द्रावतंससधर्मिणीम् परिमलपरीपाकोद्रेकं पयोमुचिकाञ्चने शिखरिणि पुनर्द्वैदीभावं शशिन्यरुणातपम् अपि च जनयन् कम्भोः लक्ष्मीमनम्बुनिकोऽप्यसौ कुसुमधनुषः काञ्चीदेशे चकास्ति पराक्रमः।